नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं मेघदूतस्य सप्तमश्लोकस्य विषये आलोचनां कुर्मः। संतप्तानां त्वमसि शरणं तत्पयोदाः प्रियायाः संदेशं मे हरधनपतेर्क्रोधविश्लेषितस्य गन्तव्याते वसतिरलका नाम यक्ष्येश्वराणां बाह्योद्यानस्थितहरशिरश्चन्द्रिका धौतहर्म्या इति। नंबर 1 पयोदाः कः मेघाः। नंबर 2 शरणम् इत्यस्यार्थः कः रक्षकाः। नंबर 3 धनपतिः कः कुबेराः। नंबर 4 प्रिया का कांता। नंबर 5 मेघदूते प्रिया का यक्षपत्नी। नंबर 6 हरः कः शिवः। अतः उच्यते अमरकोशे हरस्मर हरभर्ग त्र्यंबक त्रिपुरांतकः। नंबर 7 शिरसि इत्युक्ते किं मस्तके। नंबर 8 चंद्रिका का ज्योत्स्ना। अतः उच्यते अमरकोशे चंद्रिका कौमुदी ज्योत्स्ना। नंबर 9 धौतहर्म्या का प्रख्यालित भवना अलकापुरी इति। नंबर 10 अलका कस्य राजधानी भवति कुबेरस्य। नंबर 11 कुबेरस्य स्थानस्य नाम किं कैलास अथवा अलका। अतः उच्यते कैलासस्थानमलका अमरकोशे। नंबर 12 यक्षेश्वरः कः कुबेराः। नंबर 13 कालिदासः मेघं कामपुरीं प्रेषयामास अलकापुरीं। नंबर 14 पयोदाः इत्यस्य विग्रहवाक्यं किं पयः ददाति इति। नंबर 15 पयोदाः इत्यत्र प्रत्ययः कः कः प्रत्ययः। पयोदाः इत्यत्र केन सूत्रेण क प्रत्ययः भवति। आतोनुपसर्गे कः इत्यनेन सूत्रेण। नंबर 17 धनपतिः इत्यत्र विग्रहवाक्यं कथं भवति धनस्य पतिः। नंबर 18 धनपतिः इत्यत्र समासः कः षष्ठी तत्पुरुष समासः। नंबर 19 विश्लेषिताः इत्यत्र उपसर्गः कः बि उपसर्गः। नंबर 20 विश्लेषिताः इत्यत्र धातुः कः श्लिष आलिंगने इति धातुः। नंबर 21 विश्लेषिताः इत्यत्र प्रत्ययो निर्दिशताः णिच्
त प्रत्ययौ। नंबर 22 प्रिया इत्यस्याः विग्रहवाक्यं कथं भवति? प्रीणाति इति। नंबर 23 प्रिया इत्यत्र कः प्रत्ययः भवति? क प्रत्ययः। नंबर 24 प्रिया इत्यत्र केन सूत्रेण क प्रत्ययः भवति? इगुपध ज्ञाप्री किरः कः इत्यनेन सूत्रेण क प्रत्ययः भवति। नंबर 25 प्रिया इत्यत्र कः स्त्री प्रत्ययः विद्यते? टाप् प्रत्ययः। नंबर 26 प्रिया इत्यत्र केन सूत्रेण टाप् प्रत्ययः भवति? अजाद्यतश्टाप् इत्यनेन सूत्रेण। नंबर 27 हरः इत्यस्य व्युत्पत्तिः का? हृञ् प्लस लोट प्लस सिप् इत्युक्ते ह्रियते अनेन इति हरः। नंबर 28 बाह्यम् इत्यत्र विग्रहवाक्यं कथं भवति? बहिर्भव इति। नंबर 29 बाह्यम् इत्यत्र का वृत्तिः भवति? तद्धितवृत्तिः भवति। नंबर 30 बाह्यम् इत्यत्र प्रत्ययः कः? यय प्रत्ययः। नंबर 31 बाह्यम् इत्यत्र केन वार्तिकेन यय प्रत्ययः भवति? बहिष्षष्टिर्लोपो यय अनेन वार्तिकेन। अलका इत्यस्याः विग्रहवाक्यं किम्? अलति भूषयति इति। नंबर 33 अलका अत्र धातुः कः? अलभूषणे इति धातुः। नंबर 34 अलका इत्यत्र प्रत्ययः कः? स्कुन् प्रत्ययः। नंबर 35 अलकापुरी कस्यां दिशि अस्ति? उत्तरस्यां दिशि। नंबर 36 कुबेरस्य नगरी का? अलका। नंबर 37 अलका कस्य नाम भवति? कुबेरपुर्याः। नंबर 38 अलका नगरी कस्मिन् पर्वते अस्ति? कैलास पर्वते। नंबर 39 यक्षेश्वराणाम् इत्यत्र विग्रहवाक्यं कथं भवति? यक्ष्याणाम् ईश्वराः तेषाम्। नंबर 40 यक्षेश्वराणाम् इत्यत्र समासः कः? षष्ठी तत्पुरुष समासः। नंबर 41 यक्षेश्वराणाम् इत्यत्र बहुवचनस्य प्रयोगं किमर्थम् अकरोत् कालिदासः? अलकापुर्याम् अधिकाः यक्ष्याः आसन् इति कारणात्। नंबर 42 गन्तव्या इत्यत्र का विभक्तिः भवति?
प्रथमा विभक्ति भवति। नंबर 43 गंतव्या इत्यत्र केन सूत्रेण प्रथमा विभक्ति भवति? कृत्यानां कर्तरी वा इत्यनेन सूत्रेण। नंबर 44 पयोदाह इत्यत्र कस्मिन् अर्थे का प्रत्ययः भवति? भावार्थे। नंबर 45 संतप्तानां त्वमसि शरणम् इत्यत्र कर्ता कः? त्वम्। नंबर 46 संतप्तानां त्वमसि शरणम् इत्यत्र विशेषणं किं? शरणम्। नंबर 47 संतप्तानां त्वमसि शरणं तत्पयोदा अत्र संबोधन पदं किं? पयोदा। नंबर 48 संतप्तानां त्वमसि शरणं इत्यत्र क्रियापदं किं? असि। कस्मात् कोपाद् यक्ष्यः प्रिया विश्लेषितो भूत्? कुबेर कोपात्। नंबर 50 आतप पीड़ितानां रक्षकः कः भवतीति यक्ष्यः अवोचत्? मेघाः। नंबर 51 मेघद्वारा कः प्रियां प्रति वार्तां प्रेषयामास? यक्ष्यः। नंबर 52 पयोदाह इत्यत्र उपपदं किं? पयस्। नंबर 53 संतप्तम् इत्यत्र धातुः कः भवति? तप धातु। नंबर 55 संतप्तानां इत्यत्र प्रत्ययः कः? क्त प्रत्ययः। नंबर 56 शरणम् इत्यस्यार्थः कः? रक्षकाः। नंबर 57 शरणम् इत्यस्य पर्याय पद विषये अमरकोशे अमरसिंहः किम् अवोचत्? शरणं गृहरक्षित्रोः इत्यमरः। नंबर 58 तत् कीदृशम् अव्ययपदं भवति? प्रतिरूपकाव्ययपदं भवति। नंबर 59 प्रियायाः अत्र कस्मिन् अर्थे षष्ठी विभक्तिः कृता अस्ति? संबंध सामान्ये षष्ठी। नंबर 60 चंद्रिका धौतहर्म्या का अलका। नंबर 61 बाह्योद्यानम् इत्यत्र विग्रहवाक्यं किं भवति? बाह्यं च तत् उद्यानं च तत्। नंबर 62 बाह्योद्यानम् इत्यत्र कः समासः भवति? कर्मधारय समासः। नंबर 63 हर्म्यम् इत्यस्यार्थः कः? यत्र धनिकाः वासं कुर्वन्ति इत्युक्ते अट्टालिका। नंबर 64 हर्म्यमित्यस्यार्थः कः? धनिकवासः। हर्म्यमित्यस्यार्थः कः? धनिकवासः इति कः
कोशः कथयति नाम अमरकोशः कथयति यथा हर्म्यादि धनिनां वासाः। नंबर 65 उत्तर दिशाः अधिपतिः कः कुबेराः। नंबर 66 कुबेर नगरी कस्याम एव दिशि वर्तते उत्तरस्याम दिशि अथवा उदीच्याम दिशि। नंबर 67 कुबेर नगर्याः नाम किम अलका भवति कैलास पर्वते का पुरी विद्यते अलकापुरी। नंबर 69 नाम कीदृशं पदं भवति अव्यय पदं भवति। नंबर 70 नाम शब्दस्य पर्याय पदानि कानि उक्तानि अमरकोशे यथा प्रकाश्य संभाव्य क्रुध उपगम कृत्सन इत्यादीनि। नंबर 71 नाम शब्दः कस्मिन् लिंगे अस्ति नपुंसकलिंगे। नंबर 72 ईश्वर शब्दस्यार्थः कः प्रभुः अथवा ईशिता। नंबर 73 समृद्ध यज्ञाः कस्याम एव पुर्याम आसन् अलकापुर्याम। नंबर 74 समाप्त। नंबर 75 गंतव्या कीदृशोऽयं प्रयोगः कृत प्रयोगः इत्युक्ते कृदंत प्रयोगः। नंबर 75 कृत प्रत्ययान्त शब्द योगे का विभक्ति ही भवति षष्ठी विभक्ति भवति अतः उच्यते कृत योगे षष्ठी इति। नंबर 76 संतप्तानाम इत्यादि पद्ये किं छंदाः विद्यते मंदाक्रांता छंदाः विद्यते। अद्य एतावत् पर्यन्तं मेघदूतस्य सप्तम भागस्य विषये वयम् आलोचनां कृतवन्तः। पुनः श्वः मेघदूतस्य अष्टम भागस्य विषये आलोचनां विधास्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।